सर्वदेवकृत नमः सर्वदेवकृतश्रीलक्ष्मीस्तोत्रम् क्षमस्व भगवत्यम्बा क्षमासीले परात्परे शुद्धसत्त्वस्वरूपे च कोपा परिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत् सर्वं मृततुल्यं च निष्फलम् सर्वे सर्वरूपिणे रासे स्वर्यदिदेवीत्वं त्वत्कलाः सर्वयोषितः कैलासे पार्वतीत्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीश्वम् मत्सलक्ष्मी च भूतले वैकुण्ठे च महालक्ष्मी देवदेवी सरस्वती गङ्गा च तुलसीत्वं च सावित्री ब्रह्मलोकतः कृष्णप्रा वृन्दवनवने वने, वने कृष्णप्रिया त्वं बाण्डेरे चन्द्रा चन्दनकानने वीरजा चम्पकवने शतश्रृङ्गे च मालती मालती वने कुन्ददन्ती कुन्दवने सुशीलाकेतकीवने कदम्बमालात्वं देवी कदम्बकाननेऽपि च राजलक्ष्मी रुदुर्नम्रवदनाः शुष्कण्ठोष्टकालुका इति लक्ष्मीस्तवं पुण्यम् सर्वदेवै कृतं शिवम् यः पटे प्रातरुदाय सा मतिसुप्रियवादिनी पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम् अपुत्रो लभते पुत्रं वैष्णवं चिरजी विद्यावन्तं यशश्विनं भ्रष्टराज्यो लभेद्राज्यम् भ्रष्टश्रीर्लभते श्रियम् हतबन्धुर्लभेद्बन्धुम् धन भ्रष्टो हर्षानन्दकरं समोक्ष धर्म धर्ममोक्षसुहृत्पदम् इति सर्वदेवकृत श्रीलक्ष्मीस्तोत्रम्